प्रतिष्ठार्थं तद् विधेयकानां समर्थेन अहं किञ्चित् वक्तुम् इच्छामि। वास्तविकतया संस्कृत अस्माकं राष्ट्रस्य प्राण भवति। संस्कृतं विना भारतस्य कल्पनामपि असम्भवम्। माननीयः कानी मोझी महोदयानां प्रति मम मनसि बहु श्रद्धा अस्ति। सा तु अत्यन्त वरिष्ठ सांसद, परन्तु संस्कृतं तमिळ् मध्ये किञ्चिदपि विवादं नास्ति। अहं ज्ञातुं न पारयामि किमर्थं तेषां मध्ये असन्तोषं जातम्। संस्कृत भवति न केवल भारतस्य समग्र विश्वस्य भाषाणां जननी। अस्माकं लैटिन ग्रीक आंग्लो भाषा अपि संस्कृतसम्भवा। उड़िया भाषा तो संस्कृतस्य निकटतम भाषा, परन्तु लैटिन ग्रीक अस्माकं संस्कृत भाषायां वयं मातुः शब्दानां प्रयोगं कुर्मः। माता मातर मातर शब्दतः माटर माटर ग्रीक लैटिन मध्ये भूत्वा मादर शब्दस्य आविर्भावः भवति। तथैव